ॐ कात्यायनाय विद्महे कन्याकुमार्याय धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ महालक्ष्म्याय विद्महे विष्णुप्रियाय धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ वाग्लक्ष्मी विद्महे कामरूपाय धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ उदिशं कंसपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे होसं स्वायुधं कामाख्या देव्यै नमः। ॐ सनातन्याय विद्महे मङ्गलाय धीमहि तन्नो देवी प्रचोदयात्। ॐ विद्याधाति विद्महे साराय धीमहि तन्नो सनातने प्रचोदयात्। ॐ तुलसीपत्राय विद्महे विष्णुप्रियाय धीमहि तन्नो तुलसीदेवी नमः। ॐ महाकालाय विद्महे विष्णुप्रियाय धीमहि तन्नो कायिके विद्महे स्वाहा। ॐ परं ब्रह्मणे विष्णु गोप्यादि धीमहि विष्णुरूपाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भगवती समये स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा। ॐ उदिशं पुरुषे सपेशि भयमे समुपस्थितं यदि शक्यं शक्यं दुर्गे भस्मे स्वाहा।